संभाषणस्य कक्षायां भवतां समेषां हार्दं स्वागतम्। मित्राणि, कक्षा प्रारम्भः भवतु ततः पूर्वम् अहम् एकं शुभाशकं वदामि। आचार्यात् पादमाधत्ते पादं शिष्यः स्वमेधया, पादं सब्रह्मचारिभ्यः पादं कालक्रमेण च। इत्युक्ते यः शिष्यः भवति, यः जिज्ञासु भवति, सः संपूर्ण ज्ञानं केवलम् आचार्यात् न प्राप्नोति, केवलं स्वाध्यायात् न प्राप्नोति, तस्य अंशः अस्ति। किं आचार्यात् पादमाधत्ते, यः शिष्यः भवति सः आचार्यात् गुरोः चतुर्थांशं प्राप्नोति। गुरोः पार्श्वं गत्वा सः चतुर्थांशं प्राप्नोति। अनन्तरम् आचार्यात् पादमाधत्ते पादं शिष्यः स्वमेधया नाम स्वबुद्ध्या एव सः गुरोः यत् प्राप्तं ततः सः ज्ञात्वा पुनः कालक्रमेण च स्वमेधया च स्वबुद्ध्या सः प्राप्नोति। द्विविधम् अभवत्। पुनः तृतीयं स्वब्रह्मचारिभ्यः स्वमित्रैः सह चर्चां कृत्वा सः ज्ञानम् अर्जयति। पादं कालक्रमेण च। एवं प्रकारेण चतुर्थांशं सः कालक्रमेण समयानुसारेण एव ज्ञायते। एषः बालकः अस्ति 5 वर्षीयः 10 वर्षीयः, यदि सः चिन्तयति अहं सम्पूर्णं ज्ञानम् अस्मिन्नेव वयसि प्राप्नोमि, तत् न भवितुम् अर्हति। अतः कालक्रमेण अपि जनाः, शिष्यः जिज्ञासु कालक्रमेण अपि ज्ञानार्जनं कुर्वन्ति। अतः आचार्यात् पादमाधत्ते पादं शिष्यः स्वमेधया स्वबुद्ध्या पादं स्वब्रह्मचारिभ्यो नाम स्वमित्रेभ्यः पादं कालक्रमेण च। एवं प्रकारेण अस्माभिः ज्ञानम् अर्ज्यते। अस्तु, तर्हि अद्यतनीयकक्षां प्रारम्भं कुर्मः। मित्राणि, गतदिवसे पूर्वतनकक्षायां वयं किं पठितवन्तः, एकवारं तस्य पुनराभ्यासं कुर्मः। अस्तु, अहं जलं पिबामि, अहं चायम् अपि पिबामि। अहं जलं पिबामि, अहं चायम् अपि पिबामि। अहं संस्कृतं वदामि, अहं हिन्दीम् अपि वदामि। अहं हिन्दीम् अपि वदामि। अहं युतकं धरामि, अहं करांशुकम् अपि धरामि। करांशुकम् अपि धरामि। अहं देहलीं गच्छामि, अहं हरिद्वारम् अपि गच्छामि। देहलीं गच्छामि, हरिद्वारम् अपि गच्छामि। अहं लिखामि, अहं पठामि अपि। अहं लिखामि, अहं पठामि अपि। अहं दीपं गोलदीपं ज्वालयामि, अहं दण्डदीपम् अपि ज्वालयामि अपि। अहं रोटिकां खादामि, अहम् ओदनम् अपि खादामि। भवन्तः अपि एकमेकं वाक्यं लिखन्तु, वदन्तु च। अस्तु, स्वस्य अभ्यासस्य कृते कृपया सर्वे अपि ये केऽपि अग्रे द्रक्ष्यन्ति ते कृपया अपि इत्यस्य प्रयोगं कुर्वन्तु। अस्तु, ततः अग्रे अस्माभिः पठितम् अस्तु पठामि, अस्तु लिखामि, अस्तु आगच्छामि। स्पन्दनं कृपया अत्र आगच्छतु। कृपया वाक्यं वदतु। अस्तु वदामि। कृपया उपविशतु। अस्तु उपविशामि। कृपया उत्तिष्ठतु। अस्तु तिष्ठामि। कृपया गच्छतु। अस्तु, ज्ञातवन्तः? तर्हि अस्तु, अस्तु नाम स्वीकारोक्तिः। अस्तु गच्छामि, अस्तु आगच्छामि, अस्तु पठामि, अस्तु हसामि। अस्तु, एकवारं कार्यं करोतु, अस्तु करोमि। एवं प्रकारेण भवद्भिः तस्य प्रयोगं कर्तुं शक्नुवन्ति। अस्तु, अपि अस्तु। अहं चायं न पिबामि। प्रातः काले यदा अहम् उत्तिष्ठामि तदा अहं साक्षात् चायं न पिबामि, दुग्धं न पिबामि। तर्हि अहं जलम् एव पिबामि। अहं जलमेव पिबामि। मध्याह्नकाले भोजनसमये अहं रोटिकां न खादामि, अहं शाकं न खादामि। अहम् ओदनं सूपमेव खादामि। ओदनमेव खादामि, रोटिकां न खादामि। शयनात् पूर्वम् अहं जलं न पिबामि, दुग्धमेव पिबामि।
सो अहम संस्कृत कक्षायां संस्कृतम एव वदामि, हिंदीं न वदामि। एव अहम सत्यमेव वदामि। अहम भवतां गृहमेव आगच्छामि, भवतः गृहमेव आगच्छामि, राकेशस्य गृहं न गच्छामि। एव तो अहम संस्कृतमेव वदामि, अहम हिंदीम् एव जानामि, अहम सत्यमेव वदामि, अहम असत्यमेव त्यजामि, सत्यमेव त्यजामि, सत्यं न त्यजामि। एव इति प्रयोगं गतदिवसे अस्माभिः पठितं। ततः अग्रे किं पठितम् अस्माभिः? बालकः गच्छति, बालकः गतवान्, बालकः पठितवान्, बालकः लिखितवान्, बालकः हसितवान्, हसति हसितवान्, क्रीडति क्रीडितवान्, लिखति लिखितवान्, सः लिखति सः लिखितवान्, सः आगच्छति सः आगतवान्, सः पठति सः पठितवान्। एवं प्रकारेण अस्माभिः वर्तमानकालिक क्रियायाः भूतकालिक क्रियायां परिवर्तनं कृतं। सः गच्छति सः गतवान्, सः पठति सः पठितवान्, सः लिखति इदानीं सः लिखितवान्। एवं प्रकारेण प्रयोगः अस्माभिः कृतः। गतवान् अस्तु, गच्छति गतवान्, पठति पठितवान्, हसति हसितवान्। तथैव अहं पाठं पठामि, अहं पाठं पठितवान्, अहम् इदानीं कार्यं करोमि, अहं प्रातः काले कार्यं कृतवान्, गतवान्, पठितवान्, लिखितवान्। अस्तु, अहं कार्यं कृतवान्, अहं लेखं लिखितवान्, अहं हास्यं कृतवान्। अस्तु, अहं तत्र गतवान्, अहम् अत्र आगतवान्। एवं प्रकारेण भूतकालिक प्रयोगः अहं गतवान्, अहं पठितवान्, अहं लिखितवान्। एकवारम् अभ्यासं कुर्मः। स्पन्दनम् आगच्छति कृपया। अस्तु, अहम् एकवचनं वदामि, भवान् तस्य बहुवचनं करोतु। सः गच्छति, सः गतवान्, गतवान्, सः पठति, सः पठितवान्, सः लिखति, सः लिखितवान्, सा लिखति, सा लिखितवती, लिखितवती। अस्तु, किमर्थं? पुल्लिङ्गे अस्ति यदि भूतकालिकं तर्हि गतवान्, स्त्रीलिङ्गे अस्ति चेत् गतवती, पठितवती, हसितवती। अस्तु, छात्रा गच्छति, छात्रा गतवती, गतवती। महिला आगच्छति, महिला आगतवती, आगतवती। अहं कार्यं कृतवान्, अहं कार्यं कृतवान्। अहं लेखं लिखामि, अहं लेखं लिखितवान्, लिखितवान्। अस्तु, धन्यवादः। तर्हि लिखति लिखितवान्, लिखामि लिखितवान्, सा लिखति सा लिखितवती, सः लिखति सः लिखितवान्, सः पठति सः पठितवान्, सा लिखति सा लिखितवती। अस्तु, एवं प्रकारेण क्रियायाः परिवर्तनाभ्यासं वयं कृतवन्तः। इदानीं सः बालकः अस्ति, युवकः भविष्यति, युवकः भविष्यति। बालकः अस्ति, युवकः भविष्यति। कलिका अस्ति, पुष्पं भविष्यति। सः कार्यं करिष्यति, सः गृहं गमिष्यति। अस्तु, एकवारं तस्य अभ्यासं कुर्मः। आगच्छति कृपया। भविष्यत्कालिकम् अभ्यासं। यथा अहं वर्तमानकालिकं वदामि, भवान् तस्य भविष्यत्कालिकं रूपं वदतु। सः कार्यं करोति, सः कार्यं करिष्यति। अस्तु, भविष्यत्कालिकं न भूतकालिकं नास्ति, भविष्यत्कालिकम्। अस्तु, सः लेखं लिखति, सः लेखं लिखिष्यति, लेखिष्यति, सः लेखं लेखिष्यति। अस्तु, सः पाठं पठति, सः पाठं पठिष्यति, पठिष्यति। सः गृहं गच्छति, सः गृहं गमिष्यति, गमिष्यति। अहं गृहं गच्छामि, अहं गृहं गमिष्यामि, अहं गृहं गमिष्यामि। अहं पाठं पठामि, अहं पाठं पठिष्यामि, पठिष्यामि। अहम् अत्र आगच्छामि, अहम् अत्र आगमिष्यामि, आगमिष्यामि। धन्यवादः। तर्हि एवं प्रकारेण आगच्छामि, आगमिष्यामि, आगच्छति, आगमिष्यति, पठति, पठिष्यति, लिखति, लेखिष्यति, ददाति, दास्यति। सः
पत्रं दास्यति, सः पत्रं दास्यति। भविष्यत्काले फ्यूचर टेंस मध्ये, सो फ्यूचर समये सः दास्यति, पठिष्यति, लेखिष्यति, हसिष्यति एवं प्रकारेण सः कार्यं करिष्यति। इदानीं सः किञ्चित् किञ्चित् वाक्यं वदति, अग्रे सम्यक् संस्कृतं वदिष्यति, उत्तमं संस्कृतं वदिष्यति। सो एवं प्रकारेण अस्माभिः पठितं। च अहं भोजने रोटिकाम् ओदनं शाकं च खादामि। भोजनं खादामि, भोजने किं किं खादामि? रोटिकां शाकम् ओदनं च खादामि। अहं 9वी कक्षायां संस्कृतं गणितं सामाजिकविषयं च पठामि। च तो अहं रमेशं सुरेशं मुकुन्दं च आह्वयामि। अहं रमेशं मुकेशं सुरेशं च आह्वयामि, आवाहनं करोमि। क्रीडाक्षेत्रे सुरेशः मुकेशः मुकुन्दः च खेलन्ति। क्रीडाक्षेत्रे खेलन्ति, कः खेलन्ति? के मुकेशः सुरेशः दिनेशः च क्रीडाक्षेत्रे खेलन्ति। कक्षायां छात्रः छात्राः च सन्ति। कक्षायां छात्रः छात्राः च सन्ति। सो एवं प्रकारेण च इत्यस्य प्रयोगं वयं कृतवन्तः। ततः अग्रे बुभुक्षा अस्ति अतः भोजनं करोमि। बुभुक्षा अस्ति अतः भोजनं करोमि। पिपासा अस्ति अतः जलं पिबामि। ज्ञानार्जनं कर्तुम् इच्छा अस्ति अतः पठामि। अतः पठामि। परीक्षा निकटा अस्ति, सन्निकटा अस्ति, अतः निरन्तररूपेण अभ्यासं करोमि। अतः तो एकवारं स्पन्दनम् आगच्छति। अहं वाक्यं वदामि, भवान् अतः इति योजयतु। सो भोजनालय बुभुक्षा अस्ति भोजनालयं गच्छामि। बुभुक्षा अस्ति अतः भोजनालयं गच्छामि। पठितुम् इच्छा अस्ति विद्यालयं गच्छामि। पठितुम् इच्छा अस्ति अतः विद्यालयं गच्छामि। आम्। पुष्पचेतुम् इच्छा अस्ति वाटिकां गच्छामि। पुष्पचेतुम् इच्छा अस्ति अतः वाटिकां गच्छामि। धन्यवादः। अतः इत्यस्य प्रयोगः। सो कारणं तत्र, यत्र कारणं तत्र अतः। पिपासा अस्ति अतः जलं पिबामि। अंधकारः अस्ति अतः दीपं ज्वालयामि। सो आवश्यकता अस्ति अतः वस्तु क्रीणामि। एवं प्रकारेण अतः इत्यस्य प्रयोगं कृतवन्तः। सो मम नाम दीपचन्द्रः। अहं शिक्षकः अस्मि। अहं छात्रः अस्मि। अहं गायकः अस्मि। सो एवं प्रकारेण भवान् कः अस्ति? आगच्छति एकवारम्। आम्, भवान् कः अस्ति? अहं छात्रः अस्मि। आम्, अहं शिक्षकः अस्मि। भवान् कः अस्ति? अहं छात्रः अस्मि। अहं गायकः अस्मि। भवान् कः अस्ति? अहं सेवकः अस्मि। अहम् आरक्षकः अस्मि। भवान् कः अस्ति? अहं नायकः अस्मि। उत्तमं। तर्हि अस्मि, अहम् अस्मि। मम नाम राधिका। अहं शिक्षिका अस्मि। अहं धाविका अस्मि। स्त्रीलिंगे धाविका अस्मि। लेखिका अस्मि। प्रधानमंत्री अस्मि। राष्ट्रपति अस्मि। एवं प्रकारेण पुल्लिंगे स्त्रीलिंगे समान प्रयोगः वयं कर्तुं शक्नुमः। सो यदि बुभुक्षा अस्ति तर्हि भोजनं करोतु। यदि बुभुक्षा अस्ति तर्हि भोजनं करोतु। यदि आवश्यकता अस्ति तर्हि मम गृहम् आगच्छतु। यदि आवश्यकता अस्ति किमपि वस्तोः तर्हि मम गृहम् आगच्छतु, स्वीकरोतु। यदि पिपासा अस्ति तर्हि जलं पिबतु। यदि पिपासा अस्ति तर्हि जलं पिबतु। यदि अंधकारः भवति तर्हि अहं दीपं ज्वालयामि। यदि अंधकारः भवति तर्हि अहं दीपं ज्वालयामि। तो एक बार तस्य प्रयोगं कुर्मः। कृपया आगच्छति।
दीपं ज्वालयामि यदि यदि अन्धकारः अस्ति अंधकारः भवति तर्हि दीपं ज्वालयामि बुभुक्षा अस्ति भोजनं करोतु यदि बुभुक्षा अस्ति तर्हि भोजनं करोतु आम् पिपासा अस्ति जलं पिबतु यदि पिपासा अस्ति तर्हि जलं पिबतु इच्छा अस्ति पाठं पठतु यदि इच्छा अस्ति तर्हि पाठं पठतु सम्यक् धन्यवादः तर्हि एवं प्रकारेण यदि तर्हि यदि भवान् मम गृहम् आगच्छति तर्हि अहं रसगोलकं ददामि यदि भवान् मम गृहम् आगच्छति तर्हि अहं रसगोलकं ददामि यदि भवान् संस्कृतं पठति तर्हि निश्चयेन भवान् विद्वान् भविष्यति यदि भवान् पठिष्यति तर्हि निश्चयेन भवान् किं भविष्यति विद्वान् भविष्यति एवं प्रकारेण यदि तर्हि तत्र भवन्तः वाक्यानि लेखितुं शक्नुवन्ति तेषां वाक्यानाम् अभ्यासं कर्तुं शक्नुवन्ति भवन्तः तेषां निरन्तरेण रूपेण अभ्यासं कुर्वन्तु यथा तथा एक बार महोदयः आगच्छति कृपया आम् स्पन्दन अहं यथा करोमि भवान् तथा करोतु आम् यथा करोतु यथा अहं करोमि तथैव एषः अपि करोति एवं करोतु एवं करोतु यथा अहं करोमि तथैव एषः अपि करोति एक बार अहं यथा वदामि भवान् तथा करोतु शिरः स्पर्शतु कर्णं स्पर्शतु नासिकां स्पर्शतु हसतु धन्यवादः तर्हि यथा अहं वदामि तथा एषः कृतवान् यथा तथा यथा अहं गायामि तथैव मम मित्रमपि गायति यथा तथा यथा लता मंगेशकरः गायति तथा अन्या कोऽपि न गायति सा उत्तमा गायिका यथा सा गायति तथा अन्या न कोऽपि गायति यथा तथा यथा कालिदासः अस्ति तथा न कोऽपि अन्यः कविः यथा कालिदासः कविः अस्ति तथा न अन्यः कोऽपि कविः यथा तथा यथा सचिन तेंदुलकरः क्रीडति तथा रोहित शर्मा न क्रीडति तस्य क्रीडा शैली सचिन तेंदुलकरतः किंचित् भिन्ना तथा न क्रीडति यथा चन्द्रः अस्ति तथा नायिकायाः मुखं यथा चन्द्रः देदीप्यमानम् अस्ति तथैव नायिकायाः मुखम् अस्ति यथा तथा यथा पायसं मम मित्रं निर्माति तथा पायसम् अहं न निर्मामि यथा पायसं मम मित्रं निर्माति तथा पायसम् अहं न निर्मामि यथा लेखः स्पन्दनस्य अस्ति उत्तमं लेखः तथा लेखः मम नास्ति यथा तथा एक बार आगच्छति वाक्यं वदति यथा तथा यथा अहं लिखामि तथा जनार्दन न लिखति यथा अहं गायामि तथा सः न गायति सम्यक् यथा तथा एवं प्रकारेण यथा अहं वदामि तथा भवान् करोतु यथा अहं निर्देशयामि तथैव भवान् करोतु यथा तथा यथा सः अस्ति तथा सः नास्ति तुलनार्थकं यत्र तुलना क्रियते तत्र यथा तथा इत्यस्य प्रयोगं कर्तुं शक्नुमः भवन्तः यथा तथा इत्यस्य प्रयोगं स्वजीवने क्रियताम् यथा तथा एकवारं सर्वेषां क्रियापदानाम् एकवारं पुनराभ्यासं कुर्मः स्पन्दनम् आगच्छति तेन सह एकवारम् अभ्यासं वयं कुर्मः आवां कुर्मः भवन्तः कृपया ध्यानेन पश्यन्तु अहं वर्तमानकालिक एकवचनं वदामि भवान् तस्य भूतकालिकं क्रियापदं वदिष्यति
क्रीडति क्रीडितवान् पठति पठितवान् लिखति लिखितवान् भवति भवतः अभवत् सम्यक् खादति खादितवान् करोति कृतवान् कृतवान् शृणोति श्रुतवान् प्रेषयति प्रेषितवान् जानाति ज्ञातवान् ददाति दत्तवान् दत्तवान् सम्यक् स्मरति स्मृतवान् स्मृतवान् सूचयति सूचयितवान् सूचितवान् सूचितवान् इच्छति इच्छितवान् इदानीम् अहं पुल्लिङ्गे वदामि भवान् तस्य स्त्रीलिङ्गं करोतु क्रीडितवान् क्रीडितवती पठितवान् पठितवती लिखितवान् लिखितवती हसितवान् हसितवती नीतवान् नीतवती आनीतवान् आनीतवती कृतवान् कृतवती अस्तु स्वीकृतवान् स्वीकृतवती श्रुतवान् श्रुतवती अस्तु दत्तवान् दत्तवती स्मृतवान् स्मृतवती सूचितवान् सूचितवती रुदितवान् रुदितवती आहूतवान् आहूतवती आहूतवती सम्यक् इदानीं किञ्चित् तिष्ठन्तु आम् स्पन्दनं कृपया अहं वाक्यरूपेण वदामि भवान् तस्य भूतकालिकं करोतु सः कार्यं करोति सः कार्यं कृतवान् स्त्रीलिङ्गं किं भविष्यति सा कार्यं कृतवती सा कार्यं कृतवती सः कार्यं कृतवान् भवान् वदिष्यति सा कार्यं कृतवती सः लेखं लिखितवान् सा लेखं लिखितवती सः पाठं पठितवान् सा पाठं पठितवती सा पाठं पठितवती सः गृहं गतवान् सा गृहं गतवती सा गृहं गतवती बहु उत्तमं तर्हि एवं प्रकारेण अस्माभिः प्रथमं वर्तमानकालिकतः भूतकालिकप्रयोगः भूतकालिकस्य एक पुल्लिङ्गस्य कुत्र परिवर्तनं स्त्रीलिङ्गस्य परिवर्तनं कृतम् अस्तु मन्ये भवन्तः सम्यक् रूपेण ज्ञातवन्तः भवन्तः अपि एतस्य अभ्यासं कुर्वन्तु सः कार्यं कृतवान् सा कार्यं कृतवती सः लेखं लिखितवान् सा लेखं लिखितवती एवं प्रकारेण भवन्तः तस्य प्रयोगं कर्तुं शक्नुवन्ति तो अहं 10 वादने शयनं करोमि अहं 10 वादने शयनं करोमि अहं 6 वादने उत्तिष्ठामि अहं 10 वादने शयनं करोमि अहं 6 वादने उत्तिष्ठामि अहं 10 वादनतः 6 वादनपर्यन्तं शयनं करोमि वा निद्रां करोमि अहं 10 वादनतः 6 वादनपर्यन्तं निद्रां करोमि 10 वादनतः 6 वादनपर्यन्तम् अहं 6 वादनतः सार्ध 6 वादनतः 7 वादनपर्यन्तं व्यायामं करोमि अहं सार्ध 6 वादनतः 7 वादनपर्यन्तं व्यायामं करोमि तः पर्यन्तं राकेशः 9 वादनतः 3 वादनपर्यन्तं कक्षायां पठति राकेशः अस्ति सः 9 वादनतः सायं 3 वादनपर्यन्तं कक्षायां पठति तो 9 वादनतः 3 वादनपर्यन्तम् अस्तु मम नृत्यकक्षा सोमवासरतः बुधवासरपर्यन्तम् अस्ति मम नृत्यकक्षा अस्ति दिनत्रयस्य अस्ति सोमवासरतः बुधवासरपर्यन्तम् अस्ति तः पर्यन्तं काठगोदाम एक्सप्रेस काठगोदामतः कुत्र पर्यन्तं देहरादून पर्यन्तं चलति तः पर्यन्तं सो एवं प्रकारेण तः पर्यन्तम् एकवारम् अभ्यासं कुर्मः अहं वाक्यं वदामि भवान् तः इति योजयतु सो अहं 9 वादने विद्यालयम् आगच्छामि 3 वादने गच्छामि अहं 9 वादनं तः 3 वादनपर्यन्तं विद्यालये भवामि सम्यक् ततः पर्यन्तं सो अहं 12 वादने भोजनालयम् आगच्छामि और 12:30 पर्यन्तं भोजनं करोमि
अहं द्वादशवादनतः सार्धद्वादशवादनपर्यन्तं भोजनं करोमि। सम्यक् भोजनं करोमि। तर्हि तः पर्यन्तं सोमवासरतः बुधवासरपर्यन्तं पंचवादनतः षट्वादनपर्यन्तं भवन्तः कृपया अद्यतनीय भवतां या दिनचर्या अस्ति तत् लिखन्तु, तद् वदन्तु अपि। किं यथा अहं पंचवादने उत्तिष्ठामि, अहं पंचवादनतः सार्धपंचवादनपर्यन्तं शौचादिकार्यं करोमि, अहं सार्धपंचवादनतः सार्धषट्वादनपर्यन्तं योगासनं व्यायामं च करोमि, अहं सार्धषट्वादनतः सप्तवादनपर्यन्तं स्नानादिकं करोमि। एवं प्रकारेण तः पर्यन्तम् एतस्य प्रयोगं कुर्वन्तु भवतां दिनचर्ये। अस्तु, भवतां प्रवासः इदानीं तु न भवितुमर्हति, कारणं तत्र कोरोना सङ्कटः अस्ति, सर्वे गृहे एव सन्ति, अतः भवतां गृहतः अद्यतनीय या दिनचर्या अस्ति सा का, भवन्तः गृहे आदिनं किं किं कुर्वन्ति तद् कृपया लिखन्तु, पठन्तु, वदन्तु, तद् मया सह कृपया चर्चां कुर्वन्तु। अहं प्रतिदिनं इतः अत्र पर्यन्तम् एतत् कार्यं करोमि इति। तः पर्यन्तं, तः पर्यन्तम्। इदानीम् आगच्छति स्पन्दनं। भवान् कति वादने उत्तिष्ठति? अहं षष्ठवादने निश्चितं सत्यं वदति? षड्वादने उत्तिष्ठति, पञ्चवादने न उत्तिष्ठति? अस्तु, अद्य आरभ्य भवान् पञ्चवादने उत्तिष्ठतु, यतोहि पञ्चवादने उत्थानेन भवतः लाभः भविष्यति, अतः भवान् अद्य आरभ्य पञ्चवादने उत्तिष्ठतु। अद्य आरभ्य अहं संस्कृतं न वदामि, केवलं पठामि, शृणोमि एव। अद्य आरभ्य अहं संस्कृतं वदिष्यामि, अद्य आरभ्य अहं संस्कृतं वदिष्यामि, अद्य आरभ्य अहम् इतोपि अभ्यासं करिष्यामि। इतः परम् अहं न कृतवान्, किञ्चित् कृतवान्। अद्य आरभ्य अहम् अधिकम् अभ्यासं करिष्यामि, अद्य आरभ्य अहम् असत्यं न वदिष्यामि, अद्य आरभ्य अहम् असत्यं न वदिष्यामि, अद्य आरभ्य अहम् अधिकम् अभ्यासं करिष्यामि, अद्य आरभ्य। भवन्तः अद्य आरभ्य किं किं करिष्यन्ति? प्रतिदिनं यत् भवान् कुर्वन्ति ततः किञ्चित् अधिकम् अद्य आरभ्य एकवारं वयम् अभ्यासं कुर्मः, भवन्तः पश्यन्तु। अस्तु, भवान् अद्य आरभ्य तत्र योजयतु। अस्तु, यथा अहं निरन्तरं पाठं पठिष्यामि, अद्य आरभ्य अहं निरन्तरं पाठं पठिष्यामि। एवम्। अस्तु, अहं प्रतिदिनं 4 होरापर्यन्तं पठिष्यामि, अद्य आरभ्य अहं प्रतिदिनं 4 होराः पाठं पठिष्यामि, अहं मध्याह्ने रोटिकाम् अपि खादिष्यामि, अद्य आरभ्य अहं मध्याह्ने रोटिकाम् अपि खादिष्यामि, अद्य अहं 10 वादने एव शयनं करिष्यामि, अद्य आरभ्य अहं 10 वादने एव शयनं करिष्यामि। सम्यक्। तर्हि एवं प्रकारेण अद्य आरभ्य, तथैव अद्य आरभ्य भवन्तः यत् न कर्तुं शक्नुवन्ति चिन्ता नास्ति, श्वः आरभ्य कुर्वन्तु। अस्तु, श्वः आरभ्य अहं निश्चयेन संस्कृतं वदिष्यामि, श्वः आरभ्य। अद्य आरभ्य न कृतं चेत् चिन्ता नास्ति, परन्तु श्वः आरभ्य अहं निश्चयेन संस्कृतं वदिष्यामि, श्वः आरभ्य अहं निश्चयेन वाक्यानि लेखिष्यामि, श्वः आरभ्य। अद्य आरभ्य श्वः आरभ्य। सो श्वः आरभ्य अहं वाक्यानि लेखिष्यामि, श्वः आरभ्य अहं 4 होरापर्यन्तम् अभ्यासं करिष्यामि, श्वः आरभ्य अहं योगासनं करिष्यामि, श्वः आरभ्य। तथैव परश्वः आरभ्य, श्वः आरभ्य परश्वः आरभ्य। गतदिवसे पूर्वतने पाठे
मध्ये अस्माभिः पठितम् अद्य श्वः परश्वः प्रपरश्वः तथैव अद्य ह्यः परह्यः प्रपरह्यः तत्र केवलम् आरभ्य इति योजितुं शक्नुवन्ति यथा अद्य आरभ्य श्वः आरभ्य परश्वः आरभ्य प्रपरश्वः आरभ्य चिन्तयन्तु परश्वः आरभ्य एषा कक्षा न भविष्यति परश्वः आरभ्य वयं दूरवाण्या पुनः वार्तालापं कर्तुं शक्नुमः एषा कक्षा परश्वः आरभ्य न भविष्यति एवं प्रकारेण ह्यः आरभ्य परह्य आरभ्य प्रपरह्य आरभ्य एवं प्रकारेण भवन्तः अभ्यासं कर्तुं शक्नुवन्ति अद्यारभ्य श्वारभ्य एवं प्रकारेण तस्य प्रयोगं कर्तुं शक्नुवन्ति आम् जनार्दनः आगच्छति इदानीं जनार्दनः आगच्छति बालकः अस्ति वर्णलेखनी अस्ति लेखनी च अस्ति बालकः अस्ति अहं बालकस्य कृते लेखनीं ददामि अहं बालकस्य कृते लेखनीं ददामि अहं बालकस्य कृते वर्णलेखनीं ददामि बालकस्य कृते वर्णलेखनीं ददामि अहं जनार्दनस्य जनार्दनः एतस्य नाम अस्ति जनार्दनस्य कृते कंकणं ददामि जनार्दनस्य कृते कंकणं ददामि धन्यवादः तर्हि बालकः बालकस्य कृते जनार्दनः जनार्दनस्य कृते शिक्षकः शिक्षकस्य कृते महिला महिलायाः कृते महिला महिलायाः कृते बालिका अस्ति अहं बालिकायाः कृते चाकलेहं ददामि अहं बालिकायाः कृते चाकलेहं ददामि शिक्षिका अस्ति अहं शिक्षिकायाः कृते सुधाखण्डं ददामि अहं शिक्षिकायाः कृते सुधाखण्डं ददामि शिक्षिका अस्ति कापि तस्याः कृते किं ददामि सुधाखण्डं ददामि अहं माता अस्ति अहं मातुः कृते शाटिकाम् आनयामि आपणं गच्छामि ततः मातुः कृते शाटिकाम् आनयामि माता मातुः कृते बालकः बालकस्य कृते बालिका बालिकायाः कृते देवी देव्याः कृते एवं प्रकारेण कृते एक बार अभ्यासं कुर्मः भवन्तः पश्यन्तु बालकः बालकस्य कृते बालकः बालकस्य कृते छात्रः छात्रस्य कृते हस्तः हस्तस्य कृते विद्यालयः विद्यालयस्य कृते विद्यालयस्य कृते रमेशः रमेशस्य कृते रमेशस्य कृते शिक्षकः शिक्षकस्य कृते आचार्यः आचार्यस्य कृते आचार्यस्य कृते इदानीं विस्तरेणि महिला महिलायाः कृते बालिका बालिकायाः कृते बालिका बालिकायाः कृते नायिका नायिकायाः कृते सेविका सेविकायाः कृते अध्यापिका अध्यापिकायाः कृते अध्यापिकायाः कृते इदानीं मन्दिरं मन्दिरस्य कृते मन्दिरं मन्दिरस्य कृते भवनं भवनस्य कृते क्रीडाक्षेत्रं क्रीडाक्षेत्रस्य कृते क्रीडाक्षेत्रस्य कृते यथा मन्त्री आगच्छति मन्त्री क्रीडाक्षेत्रस्य कृते धनं ददाति क्रीडाक्षेत्रम् इतोपि समृद्धं स्यात् ततः तदर्थं किं करोति धनं ददाति मन्त्री क्रीडाक्षेत्रस्य कृते धनं ददाति सम्यक् देवी देव्याः कृते देवी देव्याः कृते द्रोणी द्रोण्याः कृते नदी नद्याः कृते नद्याः कृते सम्यक् धन्यवादः तर्हि बालकः बालकस्य कृते शिक्षकः शिक्षकस्य कृते सः शिक्षकस्य कृते उपहारं ददाति कोऽपि छात्रः अस्ति सः शिक्षकस्य कृते उपहारं ददाति माता बालकस्य कृते पायसं निर्माति माता अस्ति बालकस्य पुत्रस्य कृते पायसं निर्माति
कृते बालकस्य कृते भवन्तः कस्य कस्य कृते कस्याः कस्याः कृते किं किं कुर्वन्ति कृपया लिखन्तु वदन्तु अभ्यासं कुर्वन्तु अस्तु कृते बालकस्य कृते बालिकायाः कृते शिक्षकस्य कृते एवं प्रकारेण मातुः कृते पितुः कृते भवन्तः किं किं कुर्वन्ति तत् कृपया कुर्वन्तु अभ्यासम् अस्तु आम् एकवारम् आगच्छति स्पन्दनम् भवान् इदानीम् अत्र अस्ति प्रातः काले भवान् कुत्र आसीत् अहं प्रातः काले छात्रावासे आसम् सम्यक् स्पन्दनं प्रातः काले छात्रावासे आसीत् कुत्र आसीत् छात्रावासे आसीत् अस्तु धन्यवादः आसीत् इदानीम् अत्र अस्ति प्रातः छात्रावासे आसीत् अस्तु रामस्य पिता दशरथः आसीत् रामस्य पिता दशरथः आसीत् अस्तु प्रातः काले चषके जलम् आसीत् इदानीं जलं नास्ति प्रातः काले अत्र जलम् आसीत् तर्हि भूतकालिकः प्रयोगः आसीत् अस्तु पूर्वं मम मित्रं सुरेशः आसीत् इदानीं सः अत्र नास्ति पूर्वम् अत्रैव आसीत् इदानीं नास्ति आसीत् अस्तु राजा आसीत् एकः राजा आसीत् अस्तु एवमेव प्रकारेण भवन्तः प्रयोगं कर्तुं शक्नुवन्ति भूतकालिकः प्रयोगः अस्ति आसीत् अस्तु यथा सुरेशस्य मित्रं दिनेशः आसीत् सुरेशः अस्ति तस्य मित्रं दिनेशः आसीत् सम्यक् मम पार्श्वे एका दूरवाणी आसीत् एका दूरवाणी आसीत् पूर्वम् आसीत् इदानीं नास्ति तो पुरातनी दूरवाणी आसीत् एवमेव प्रकारेण भवन्तः प्रयोगं कर्तुं शक्नुवन्ति आसीत् तो तथैव तस्य बहुवचने आसन् यथा दशरथस्य 4 पुत्राः आसन् रामस्य पिता दशरथः आसीत् दशरथस्य 4 पुत्राः आसन् अस्तु राजा सगरस्य 60,000 पुत्राः आसन् एकः आसीत् बहवः आसन् भूतकालिकम् आसीत् आसन् सम्यक् यथा सगरस्य राजा सगरस्य 60,000 पुत्राः आसन् 5 पाण्डवाः आसन् 5 पाण्डवाः आसन् सो तथैव 4 कति 100 कौरवाः आसन् कौरवाः कति आसन् 100 कौरवाः आसन् बाल्यकाले मम बहूनि मित्राणि आसन् इदानीं न्यूनानि सन्ति पूर्वं मम बहूनि मित्राणि आसन् सो प्राचीन बाल्यकाले मम पार्श्वे बहूनि क्रीडनकानि आसन् बहूनि क्रीडनकानि आसन् तर्हि वर्तमानकाले सन्ति प्राचीनकाले भूतकाले च किम् आसन् एकः इति अस्ति चेत् आसीत् बहुवचने अस्ति चेत् आसन् सो एकः आसीत् बहवः आसन् सो पाण्डुः एकः राजा आसीत् तस्य 5 पुत्राः आसन् रामस्य पिता दशरथः आसीत् दशरथस्य 4 किम् आसन् पुत्राः आसन् एवं प्रकारेण आसीत् आसन् सो इदानीम् अहम् इदानीम् अत्र अस्मि अहम् इदानीम् अत्र अस्मि प्रातः काले अहं छात्रावासे आसम् इदानीम् अत्र अस्मि प्रातः काले अहं छात्रावासे आसम् ह्यः अहम् अभियांत्रिकी प्रयोगशालायाम् आसम् गतदिने अहम् अभियांत्रिकी प्रयोगशालायाम् आसम् बाल्यकाले अहं बहु चञ्चलः आसम् बाल्यकाले अहं बहु चञ्चलः आसम् यदा अहम् इत्यनेन सह भूतकालिकप्रयोगः भवति तदा आसम् अस्तु अहं चतुरः आसम् अहं चञ्चलः आसम् अहं गतसप्ताहे
छात्रावासे आसम् गतसप्ताहे भवन्तः गतसप्ताहे गतदिने कुत्र कुत्र आसन् एकवारं वदन्तु लिखन्तु च सम्यक् आसम् अहम् आसम् सः आसीत् ते आसन् अहम् आसम् सः आसीत् ते आसन् एक बार आगच्छति स्पन्दनम् अहं प्रश्नं करोमि भवान् तस्य उत्तरं ददाति अस्तु यथा अहं प्रश्नं करोमि भवान् प्रातः काले कुत्र आसीत् अहं प्रातः काले छात्रावासे आसम् आसम् अहम् उक्तवान् भवान् कुत्र आसीत् एषः उत्तरं दत्तवान् अहं छात्रावासे आसम् अस्तु अस्तु भवान् गतदिने कुत्र आसीत् अहं गतदिने छात्रावासे एव आसम् छात्रावासे एव आसम् सम्यक् भवान् गतसप्ताहे सायंकाले क्रीडाक्षेत्रे आसीत् वा न अहं छात्रावासे आसम् तर्हि एवं प्रकारेण अहम् आसम् भवान् आसीत् सः आसीत् एवं प्रकारेण सम्यक् ज्ञातवन्तः तर्हि एवमेव भवन्तः पठितुं शक्नुवन्ति ज्ञातुं शक्नुवन्ति अभ्यासं कुर्वन्तु कृपया अधिकाधिकं भवन्तः व्याकरणं जानन्ति चेदपि तर्हि तस्य अभ्यासं कुर्वन्तु यावत् पर्यन्तं भवन्तः अभ्यासं न करिष्यन्ति तावत् पर्यन्तं भवन्तः व्याकरणं तु ज्ञातुं शक्नुवन्ति साहित्यं ज्ञातुं शक्नुवन्ति परन्तु संस्कृतव्यवहारे संस्कृतं भवतां व्यवहारे कथम् आगन्तुं शक्नोति व्यवहारेणैव अभ्यासेनैव कृपया मम निवेदनमस्ति मम अत्र आगमनस्य केवलम् एतदेव प्रयोजनमस्ति यत् भवन्तः स्वगृहे भूत्वा अधिकाधिकं संस्कृतमय वातावरणं निर्मान्तु भारतं संस्कृतमयं कुर्वन्तु इति एव मम निवेदनमस्तु तर्हि अद्य वयम् एतदेव पठामः एकां कथां श्रावयित्वा अद्यतनपाठं समापयामि अस्तु एकः भिक्षुकः आसीत् सः प्रतिदिनं भिक्षाटनं करोति स्म प्रतिदिनं तस्य कार्यं भिक्षाटनं सः करोति स्म एकस्मिन् दिवसे सः पर्याप्तं धनमपि अन्यच्च तेन सह एकं पिष्टघटं गोधूमचूर्णं जानन्ति भवन्तः गोधूमचूर्णस्य पिष्टघटं प्राप्तवान् सः गृहम् आगतवान् गृहे तस्य यत्र गृहम् आसीत् तत्र यत्र तस्य शय्या आसीत् शय्यायाः उपरि तस्य एकं नागदन्तम् आसीत् नागदन्ते सः तं पिष्टघटं स्थापितवान् अधः तस्य शयनं कृतवान् एवं सः चिन्तयन् आसीत् किं चिन्तयति सः चिन्तयति यत् यदा देशे दुर्भिक्षः भविष्यति दुर्भिक्षो नाम अकाल यदा देशे दुर्भिक्षः भविष्यति तदा एतस्य पिष्टघटस्य मूल्यं शताधिकं भविष्यति बहु अधिकं भविष्यति पुनः अहम् एतत् पिष्टघटं विक्रयणं कृत्वा एकाम् अजां क्रेष्यामि अजा जानन्ति भवन्तः एकाम् अजां क्रेष्यामि शनैः शनैः मम पार्श्वे अजसमूहः भविष्यति सः चिन्तयति शयनं कुर्वन्नेव पिष्टघटः अस्ति उपरि नागदन्ते सः चिन्तयति किं यदा देशे दुर्भिक्षः भविष्यति एतस्य घटस्य मूल्यं बहु अधिकं भविष्यति अहम् एतत् घटं विक्रीय एकाम् अजां स्वीकरिष्यामि क्रेष्यामि शनैः शनैः मम पार्श्वे अजसमूहः भविष्यति अजसमूहं विक्रीय अहं बहून् धेनून् क्रेष्यामि सम्यक् धेनुसमूहः मम पार्श्वे भविष्यति पुनः अहं धेनून् अपि किं विक्रयणं करिष्यामि धेनूनां विक्रयणं कृत्वा एकां महिषीं क्रेष्यामि महिषीम् अपि शनैः शनैः मम पार्श्वे महिषी समूहः भविष्यति एवं प्रकारेण किं करिष्यामि महिषीमपि विक्रीय एकम् अश्वं क्रेष्यामि शनैः शनैः मम गृहे किं भविष्यति एक बहु अश्वसमूहः भविष्यति अहं धनिकः भविष्यामि तदा मया सह कश्चन श्रेष्ठः ब्राह्मणः स्वस्य पुत्र्याः विवाहं करिष्यति तो यह धनिकः भवति यत् शनैः शनैः कालक्रमेण मम सन्ततिः एकः पुत्रः भविष्यति यदा मम पुत्रः जानुबलेन अश्वशालां प्रति गच्छन् भविष्यति तदा अहं स्वपत्नीं
तीव्रस्वरेण वदिष्यामि भो रक्षतु मम पुत्रं यदा सा मम वार्तां न श्रोष्यति तदा अहं तां पादेन ताडयिष्यामि इति सः चिन्तयति स्म। तदा एव तेन किं कृतं स्वस्य पादेन तं पृष्ठघटं नष्टं कृतम्। मन्ये भवन्तः एतस्याः कथायाः भावं ज्ञातवन्तः स्युः। कः भावः? यत् केवलं चिन्तनमेव करणेन अस्माकं लाभः नास्ति। अस्तु, यदि वयं चिन्तयामः चेत् यथा महोदयः वदति तथैव अहमपि संस्कृतं वक्तुं शक्नोमि वा ततः सम्यक् संस्कृतं वक्तुं शक्नोमि, तेन लाभः नास्ति। भवन्तः मत्तः बहु अधिकं जानन्ति इति मम आशा विश्वासः अस्ति। परं यदा पर्यन्तं भवन्तः न वदिष्यन्ति, मुखोद्घाटनं न करिष्यन्ति, तदा पर्यन्तं भवतां मुखे संस्कृतरूपी देवी वाक् नागमिष्यति। अतः मम निवेदनं, यथा सः भिक्षुकः केवलं चिन्तनमेव करोति, यद् अस्ति तदपि गच्छति। किं भविष्यति? यदा भवन्तः केवलं चिन्तनमेव करिष्यन्ति चेत् यद् ज्ञानम् अस्ति तदपि नष्टं भविष्यति। अतः मम निवेदनं, स्वस्य ज्ञानस्य प्रसारं क्रियतां, स्वस्य ज्ञानस्य अपरेभ्यः दीयतां स्वस्य ज्ञानम्, अन्यच्च संस्कृतभाषां स्वमुखे आनयन्तु इति उक्त्वा एव अद्यतनपाठं समापयामि। श्वः पुनः मिलामः। नमस्कारः, धन्यवादः।